नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवैश्रेष्ठ पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। इति गणपतिस्तोत्रं सम्पूर्णम्। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवैश्रेष्ठ पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। इति गणपतिस्तोत्रं सम्पूर्णम्। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम्
अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवैश्रेष्ठ पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। इति गणपतिस्तोत्रं सम्पूर्णम्। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवैश्रेष्ठ पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। इति गणपतिस्तोत्रं सम्पूर्णम्। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव।
चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारोणवैश्रेष्ठ पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। इति गणपतिस्तोत्रं सम्पूर्णम्। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारोणवैश्रेष्ठ पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। इति गणपतिस्तोत्रं सम्पूर्णम्। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रद